गणपतये नमः। ॐ अग्निर्होता नो अध्वरे वाजी सन्परीणीयते। देवो देवेषु यज्ञाः परित्रिवेष्ट्यध्वरीयात्यग्निरथीरिव आ देवेषु प्रयो दधात् परिवाजपतिः हविरग्निर्हव्यान्यक्रमीत् दधद्रत्नानि दाशुषे अयं यस्सृञ्जाये पुरोदैववाते समिध्यते द्युमां अमित्रदम्भनः अस्याघा वीर इवातोऽग्नेरीशीतमर्त्याः तिग्मजम्भस्य मेहुषाः तमर्वन्दन्नसाः नसिमारुषन्न दिवशिशुं मर्मृज्यन्ते दिवे दिवे बोधद्यन्मा हरिभ्यां कुमारस्साह देव्यः अच्छानहूद उदारम् उदत्याय जता हरिः कुमारात्साह देव्यात् प्रयाता सद्य आददे एषवान् देवा वश्विना कुमारस्साह देव्यः दीर्घायोरस्तु सोमकः तंयुमन्देः वावश्विना कुमारं साह देव्यं दीर्घायुषं कृणोतन। ॐ कुमारं माता युवतिः समुब्धं गुहाः बिभर्ति न ददाति पित्रे अनेकमस्य न मिनज्जनाः सः पश्यन्ति लिहितमरतौ कमेतं युवते कुमारं पेशीः बिभर्षि महिषी जजान पूर्वीर्हि गर्भः शरदोः ववर्धा पश्यञ्जातं यदसूतमाता हिरण्यदन्तं शुचिवर्णमारात् क्षेत्रादपश्यमायुधामिमानं ददानो अस्मा अमृतं बिभृक्वत् किं मामानिन्द्राहृणवन्ननुक्ताः क्षेत्रादपश्यं सडुतश्चरन्दं सुमद्योथन्न पुरुषोभमानं नदा अगृभ्रन्न जनिष्ठहिषः फलिग्निरुद्योवतयोः भवन्ति केमेः मर्यकं वियवन्तगोभिर्न येषां गोपा अरणश्चिदास ययीहिञ्जगृभुरवदे सृजन्त्वा जाति पश्व उपनश्चिकित्वान् वसां राजानं वसतिं जनाः नामरातयो निदधुर्मर्त्येषु ब्रह्माण्यत्रैरवतं सृजन्तु निन्दितारो निन्द्यासो भवन्तु शुनश्चिच्छेपन्निदीतं सहस्राद्यूपादमुञ्चो अशमिष्टहिषः एवास्मदग्ने विमो मुग्धिपाशान्होतश्चिकित्व इह तु निषद्य हृणीयमानो अपहिमदय्येः प्रमे देवानां व्रतपा उवाच इन्द्रो विद्वान् अनुहित्वा चचक्षते नाहमग्ने अनुशिष्ट आगां विज्योतिषा बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्माया सहते दुरे वाशिषीः ते शृङ्गे रक्षसे विनिक्षे उत स्वानासोः दिविषं त्वग्ने स्तिग्मायुधा रक्षसे हन्दवा उ मदेः चिदस्य प्ररोजन्ति भामानवरन्दे परिबाधो अदेवीः एतन्ते स्तोमन्तु विजातविप्रो रथन्नधीरस्वपाः अदक्षं यदीदग्ने प्रतित्वं देवहर्या सर्वतीरप एनादयेम तु विग्रीवो वृषभो वा वृधानोः शत्रुवा अर्यसमजातिवेदाः इदीममग्निममृताः अवोचन् बर्हिष्मते मनवे शर्मायं सद्धविष्मते मनवे शर्मायं सदि। ॐ ये यज्ञेन दक्षिणया समक्ता इन्द्रस्य सख्यममृतत्वमाह नश तेभ्यो भद्रमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सुमेधसः
य उदाजन् पितरो गोमयं वस्वर्तेनाभिन्दन् परिवत्सरे वलं दीर्घायुत्वमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सोमेधसः यर्देन सूर्यमारोहयन् दिव्यप्रार्थयन् पृथिवीं मातरम्बी सुप्रजास्त्वमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सोमेधसः अयन्नाभाः वदति वल्गुवोः गृहे देवपुत्रार्षयस्तच्छृणोतन सुब्रह्मण्यमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सोमेधसः विरूपास ईदृशयस्तयुद्गम्भीरवेपसः ते अङ्गिरसस्सो नवस्ते अग्नेः परिजज्ञिरे ये अग्नेः परिजज्ञिरे विरूपासो दिवस्परि नवग्वो नुदशग्वो अङ्गिरस्तमस्य चाह देवेषु मंहते इन्द्रेण युजा निसृजन्त वाग्हतोः व्रजङ्गोमन्तमश्विनं सहस्रं मे ददतो अष्टकर्ण्या अश्रवो देवेष्वक्रत प्रणोनञ्जायतामयं मनुस्तोक्मे एव रोहतु यस्सहस्रं शदाश्वं सद्यो दानायमं हते न दमश्नोति कश्चन दिव इव सान्वारभं सावर्ण्यस्य दक्षिणा विसिन्धुरिव पप्रथे उत दासा परिविषेस्मद्दिष्टिगोपरीनसा यतस्तुर्वश्च मामहे सहस्रदाग्रामणिर्मारीषन्मनः सूर्येनास्य यतमानयितु दक्षिणा सावर्णेर्देवाः प्रदिरन्त्वायुर्यस्मिन्नश्रान्ता असनामवाचं तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्।